निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। ॐ श्रीकृष्णपरब्रह्मणे नमः। ॐ श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता। अष्टादशोऽध्यायः। अष्टादशोऽध्यायः। मोक्षसंन्यासयोगः। मोक्षसंन्यासयोगः। श्रीभगवानुवाच। श्रीभगवानुवाच। निश्चयं शृणु मे तत्र। निश्चयं शृणु मे तत्र। त्यागे भरतसत्तमा। त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र। त्यागो हि पुरुषव्याघ्र। त्रिविधः सम्प्रकीर्तितः। त्रिविधः सम्प्रकीर्तितः। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा। त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः।